सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं षष्ठस्कन्धः अथ षष्ठोऽध्यायः। श्रीशुक उवाच ततः प्राचेतसोऽसिज्ञाम् अनुनीतस्वयम्भुवा षष्ठीं सञ्जनयामास। दुहित्रोः पितृवत्सलाः दशधर्म्या कायेन्दोः द्विषट्रिणवदत्तवान् भूताङ्गिरः कृशाश्वेभ्यो द्वे दाक्ष्याय चापरागा नामधेयान्यमूषां त्वं सापत्न्यानां च मे शृणु यासां प्रसूतिप्रसवैः लोकापूरितास्त्रयः भानुर्लम्बा ककुब्जामिः विश्वासाध्या मरुत्वती वसुर्मुहूर्ता सङ्कल्पा धर्मपत्न्यः सुतान् शृणु भानोस्तु देवऋषभ इन्द्रसेनस्ततो नृप विद्योत आसिल्लम्भायाः ततश्च स्तनयित्नवः ककुभः सङ्कटस्तस्य कीकटस्तनयो यतः भुवो दुर्गानि जामेयः स्वर्गो नन्दिस्ततो भवत् विश्वे देवास्तु विश्वाया अप्रजान्स्तान् प्रचक्षते साध्यो गणस्तु साध्याया अर्थसिद्धिस्तु तत्सुतः मरुद्वांश्च जयन्तश्च मरुत्मत्यां बभूवतुः जयन्तो वासुदेवांशः उपेन्द्र इति यं विदुः मौहूर्तिका देवगणा मुहूर्तायाश्च जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजम् सङ्कल्पायाश्च सङ्कल्पः कामसङ्कल्पजः स्मृतः वसवोष्टौ वसोः पुत्राः तेषां नामानि मे शृणु द्रोणः प्राणो ध्रुवोर्गोऽग्निः दोषो वसुर्विभावसुः द्रोणस्याभिमतिः पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या सहायुः पुरोजवः ध्रुवस्य भार्या धरणिः असूत विविधाः पुरः अर्कस्य वासना भार्या पुत्रास्तर्षादय स्मृताः अग्नोर्भार्या वसोर्दारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः दोषस्य शर्वरी पुत्रः शिशुमारो हरेः कलां वसोराङ्गिरसी पुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषो भूत् विश्वे साध्या मनोसुताः विभावसोरासूतोषा व्युष्टं रोचिषमातपं पञ्चयामोत भूतानि येन जागृति कर्मसु सरूपासूतभूतस्य भार्या रुद्रांश्च कोटिशः रैवतोजो भवो भीमो वाम उग्रो वृषा कपिः अजैकपादहिर्बुध्न्यो बहुरूपो महानिति रुद्रस्य पार्षदाश्चान्ये घोरा भूतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी पितॄनत अतर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सति कृशाश्वार्चिषि भार्यायां धूम्रकेशमजीजनत् दिशनायां वेदशिरो देवलं वयुनं मनुं तार्क्ष्यस्य विनता कद्रुः पतङ्गीयामिनीति च पतङ्ग्यसूतपतघान् यामिनी शलभान्नत सुपर्णासूतगरुडं साक्षात् यज्ञेशवाहनं सूर्यसूतमनूरुं च
कद्रूर्नागाननेकशः कृतिकाधीनि नक्षत्राणीन्दो पत्न्यस्तु भारत दक्षशापात्सो न पत्न्यस्तासु यक्ष्मग्रहार्तितः पुनः प्रसाध्यतं सोमः कलालेभेक्षयेद्धिताः शृणु नामानि लोकानां मातॄणां शङ्कराणि च अतः कश्यपपत्नीनां यत्प्रसूतमिदं जगत् अधितिर्धितिर्धनुकाष्ठा अरिष्टा सुरसायिला मुनिः क्रोधवशाताम्रा सुरभिः सरमातिमिः तिमेर्यादो घनासन् श्वपाधा सरमासुताः सुरभेर्मयषा गावो ये चान्ये द्विषभा नृप ताम्रायाश्येन कृद्राध्या मुनेरप्सरसां घनाः दन्दशोकादयः सर्पाः राजन् क्रोधवशात्मजाः इलाया भूरुहाः सर्वे यातु धानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठाया द्विषपेतराः सुता धनोर्येकषष्टिः तेषां प्राधानिकान् शृणु द्विमूर्धा शम्बरोररिष्टो हयग्रीवो विभावसुः अयो मुखशङ्कुशिराः स्वर्भानुः कपिलोरुणः पुलोमा वृषपर्वाच्च एकचक्रो अनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तश्च दुर्जयः स्वर्भान्नो सुप्रभां कन्याम् उवाहनमुचिक्किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुतायाश्च चतस्रश्चारुदर्शनाः उपदानवीहयशिरा पुलोमा कालकात्तता उपधानवीं हिरण्याक्षः क्रतुर्हयशिरां नृप पुलोमां कालकां च द्वे वैश्वानरसुते दुःखः उपयेमेत भगवान् कश्यपो ब्रह्मचोदितः पौलोमाः कालकेयाश्च दानवा यद्धशालिनः तयो षष्टिसहस्राणि यज्ञज्ञांस्ते पितुः पिता जगान स्वर्गतो राजन् एक इन्द्रप्रियङ्करः विप्रचित्ति सिंहिकायां शतं चैकमजीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं यवुपागतः हतात श्रूयतां वंशो योधितेरनुपूर्वशः यत्र नारायणो देवः स्वांशेनावतरत् विभुः विवस्वानर्यमा पूषा त्वष्टात् सविता भगः दाता विधाता वरुणो मित्रशक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासूयत वै मनुं मिथुनं च महाभागा यमं देवं यमिं तथा सैव भूत्वा तवडवा नासत्यौ सुषुवे भुवि छाया शनैश्चरं लेभे सावर्णिं च मनुं ततः कन्यां च तपतिं यावे वौरे संवरणं पतिं अर्यं नो मातृका पत्नी तयोश्चर्षणयः सुताः यत्र वै मानुषी जातिः ब्रह्मणा चोपकल्पिता पूषानपत्यः पिष्टाधो भग्नदन्तो भवत्पुरा योऽसौ दक्षाय कुपितं जगास विवृतद्विजः त्वष्टुर्धैर्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं वौरिरे सुरगणाः
स्वश्रियं द्विषतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः। नारायणाखिल गुरु भगवन् नमस्ते।